नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। यस्य निःश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। परमेश्वरस्य कृपया सद्गुरूणां रामकृष्णपरमहंसानां च अनुग्रहेण आरब्धायां कार्यशालायां व्याख्यानमालायां द्वितीयं दिनं व्याख्यानम् आरभे। ह्यः तावत् मङ्गलश्लोके स्वयं ग्रन्थकारः आध्वर्यवस्य यज्ञेषु प्राधान्याद् व्याकृतः पुरा यजुर्वेदोऽथ होत्रार्थं ऋग्वेदो व्याकरिष्यते इति आदौ यजुर्वेदः व्याकृतः, तदनन्तरं ऋग्वेदव्याख्यानं करोमि इति प्रतिज्ञां कृतवान्। तत्रैव शङ्का उत्थापिता, किमर्थम् आदौ यजुर्वेदः व्याख्यातः ऋग्वेदः किल व्याख्येयः? प्राथम्यमस्ति तस्मात् जिज्ञात् सर्वदर्शः सामान्यजिज्ञिरे इति पाठेन प्राथम्यम्। एवं न केवलं पाठेन किन्तु यजुषा साम्ना वा क्रियते तत् शिथिलं भवति, यदृचा क्रियते तदेव दृढं भवति इति दार्ढ्यसम्पादकत्वात् मन्त्रकाण्डेषु यजुर्वेदिभिः अध्वर्यवादिभिरपि केचन ऋचः प्रयोक्तव्याः इति तेषामपि ऋग्विधानात् साम्नां ऋग् आश्रितत्वात् नारदादिभिरपि आदौ ऋग्वेदस्यैव अध्येयत्वेन उक्तत्वात् ऋग्वेदं भगवोऽध्येमि यजुर्वेदं सामवेदम् अथर्वाणं चतुर्थम् इति बहुभिः कारणैः ऋग्वेदः एव किल आदौ व्याख्येयः इति शङ्कायाम् उत्थापितायां, यद्यपि वेदपारायणे जपे ब्रह्मयज्ञादिषु ऋग्वेदस्य प्राथम्यं भवतु नाम यज्ञस्य तु अर्थज्ञानस्य यज्ञानुष्ठानार्थत्वात् तत्र यज्ञानुष्ठाने यजुर्वेदस्यैव प्रधानत्वात् तद्व्याख्यानम् आदौ युक्तम् इत्युक्त्वा तत्प्राधान्यञ्च काचित् ऋगेव आह। ऋगेव तत्र प्रमाणं। तत्र यजुर्वेदस्य यज्ञे प्राधान्ये सा च ऋग एवं वर्तते। ऋचान् त्वः पोषमास्ते पुष्वान् गायत्रन्त्वो गायति शक्वरीषु ब्रह्मा त्वो वदति जात विद्यां यज्ञस्य मात्रां विमीमीत उत्वः। ऋचां त्वः पोषमास्ते पुष्वान्।
स्वशब्दः एकपर्यायः अकारान्तः सर्वनामसंज्ञकः एकः ऋजाम् उपुष्वान् एकः ऋत्विक् उपुष्वान् ऋचां पोषं कुर्वन् आस्ते नाम होत्रनामकः होत्रसंज्ञकः ऋत्विक् भवति यागे ऋग्वेदगतान् मन्त्रान् वदति तेषु प्रथमः प्रधानः होतृगणः यद्यपि अस्ति तत्र तस्य गणस्य अध्यक्षः सः भवति होता सः ऋत्विक् सः होता एकस्याः देवतायाः मन्त्राः बहवः विषगलिततया भवन्ति बहवः मन्त्राः तान् मन्त्रान् संगृह्य एकीकृत्य एतावद्भिः ऋग्भिः एतावतीभिः ऋग्भिः इदं शस्त्रं पुष्टिं प्राप्नोति सः पुष्वान् पोषणकर्ता ऋचां पोषं कुर्वन् आस्ते ऋचान्तः पोषमास्ते अतः यागाङ्गतया विद्यमान शस्त्रादिक्लुप्तिं कश्चित् एकः ऋत्विक् करोति सः होता एतस्याः ऋचः तात्पर्यं निरुक्तकारः यास्कः संक्षिप्य दर्शयति इति ऋत्विक्कर्मणां विनियोगमाचष्टे पुनरपि स एव प्रथमं पादं विवृणोति ऋचाम् एकः पोषमास्ते पुष्वान् होतर्गर्चनि होतार्गर्चनि त्वशब्दः एकपर्यायः होतृविशेषणं होतृनामकः एकः ऋत्विक् यज्ञकाले स्वकीयवेदगतानां ऋचां पुष्टिं कुर्वन् आस्ते भिन्नप्रदेशेषु आम्नातानां ऋचां संघम् एकत्र सम्पाद्य एतावद् इदं शस्त्रमिति क्लुप्तिं करोति सेयं पुष्टिः पुष्टिकरणं नाम ऋचां संग्रहेण शस्त्रनिर्माणं शस्त्रक्लुप्ति नियमनं शस्त्रक्लुप्तिकरणं तत् कुर्वन् आस्ते होता द्वितीयः गायत्रन्त्वो गायति शक्वारीषु अथ द्वितीयं पादं विवृणोति एकः गायत्रं गायन्तं गायत्रमिति गैधातोः स्तुतिः अर्थः धातूनाम् अनेकार्थत्वात् गायत्रम् एको गायति शक्वरीषु उद्गाता स्तुतिकरणभूतं साम शक्वरी नामके छंदसी गायति उद्गाता गायत्रं गायतेः स्तुतिकर्मणः शक्वर्यः ऋचः शक्नोतेः तद्यदा आभिः वृत्रम् अशकद्धन्तुं तत् शक्वरीणां शक्वरीत्वम् इति विज्ञायते अतः वृत्रनाश सामर्थ्यं येषां मन्त्राणाम् अस्ति ता शक्वर्यः शक्वरी संज्ञके छन्दसि तेन छन्दसा या बद्धा ऋत् तस्यां रुचि गानं करोति सामगानं करोति उद्गाता उद्गात्रनामकः एकः ऋत्विक् गायत्रशब्दाभिधेयं स्तोत्रम् गायत्रशब्देन स्तोत्रम् उच्यते भावे प्रत्ययः इति हेतोः गायत्रं शक्वरीषु एको गायति
गायत्रन्तो गायति शक्वरीषु एकः त्वशब्दस्य एकः इत्यर्थः शक्वरीषु गायत्रं गायति एकः उद्गातनामकः ऋत्विक् शक्वरी संज्ञके छन्दसि विद्यमाने मन्त्रे गायति स्तुतिं करोति शक्वरी शब्दाविधेयासु ऋक्षु गायति धातूनाम् अनेकार्थत्वेन स्तुतिक्रियावाचिनः गायति धातोः उत्पन्नः अयं गायत्र शब्दः शक्वरी शब्दस्तु शक्नोतेः उत्पन्नः वृत्रं शत्रुं हन्तुं शक्नोति आभिः ऋग्भिः इत्येषा व्युत्पत्तिः कस्मिंश्चित् ब्राह्मणे विज्ञायते ब्रह्मा त्वो वदति जातविद्याम् एकः ब्रह्मा जातविद्यां वदति एकः ब्रह्मैको जाते जाते विद्यां वदति विद्या नाम अनुज्ञा इत्युच्यते ब्रह्मा सर्वविद्यः सर्वं वेदितुमर्हति ब्रह्मनामकः एकः ऋत्विके जाते जाते तदा तदा उत्पन्ने यज्ञे प्रस्तुते प्रणयनादिकर्मणि विद्याम् अनुज्ञां वदति ब्रह्मणः इदं कार्यं भवति ब्रह्मन् प्रोक्षिष्यामि इति ब्रह्मणः निवेदने सति ब्रह्मा जपं कृत्वा ओं प्रोक्ष इति प्रेषयति ब्रह्मणः निकटे निवेदनम् अकृत्वा तेन उत्तरे अदत्तेव प्रोक्षणं न कर्तव्यम् यद्यपि प्रोक्षणम् अध्वरिरेव करोति तथापि ब्रह्मणः निकटे अनुज्ञां सम्प्राप्यैव अग्रे कर्माणि कर्तव्यानि अतः हविर्निर्वापने प्रोक्षणे प्रणयने मध्ये कदाचित् दोषसम्भवेपि प्रायश्चित्तार्थम् एवं प्रायश्चित्तं करिष्यामि इति अनुज्ञाप्य तेन अङ्गीकृते सति प्रायश्चित्ताहुतिः कार्या इति स च ब्रह्मनामकः एकः ऋत्विकी जाते जाते तदा तदा उत्पन्ने यज्ञे प्रस्तुते प्रणयनादिकर्मणि विद्याम् अनुज्ञां वदति ब्रह्मन् अपप्रणयिष्यामि इत्येवं विधं सम्बोधितः सन् ओं प्रणय इत्यनुजानाति स च ब्रह्मा वेदत्रयोक्त सर्वकर्माभिज्ञः तस्माद् योग्यतां दृष्ट्वा तत्तदनुज्ञातुं सति प्रमादे समाधातुं च समर्थः इति छन्दसां रसेन आर्तुज्यं करोति छन्दसां हैषभिषग्यद्ब्रह्मा ऐतरे ब्राह्मणे कदाचित् एवं पृष्टमासीत् यज्ञे कर्मणि ब्रह्मा किं करोति न किमपि करोति खलु अध्वर्युस्तावत् ग्रहग्रहणं करोति पुरोडाशादि प्रचारं करोति प्रधानः तं विना वेदिनिर्माणं युष्टिः सोमक्रयः सर्वत्र अध्वर्यं विना यज्ञः नास्ति एव अध्वर्युः तावत् करोति अन्यः न कश्चित् तादृशः करोति कार्यं यज्ञे अतः अध्वर्यवे दक्षिणा नीयते होता तावत् होतुः कार्यं नाम शरीरायाससाध्यं कार्यं न्यूनं किन्तु एकत्र उपविष्टः सन्नेव बहून् मन्त्रान् वदति बहवः मन्त्राः याकादिदृष्टिश्चेत् तत्र सामिधेन्यः याज्याः पुरोणुवाक्याः जपः इत्यादिकं राजक्रयः कर्तव्यः राजशब्देन सोमः सोमलता उच्यते क्रयणे प्राप्ते तदर्थं सोमस्य स्तुतिः क्रयणानन्तरम् इष्ट्यर्थं विष्णोः स्तुतिः प्रतिदिनं धर्माख्य अविषः स्तुत्यर्थं प्रवर्ग्यकर्म इति होता उपविष्टः सन्नेव वाचा व्यापारं बहु करोति अतः होतुः दक्षिणा नीयते इत्यत्र
सः किञ्चित् कार्यं कृतवान् इति ज्ञायते। उद्गाता उदगासीन्म इत्युद्गात्रे दक्षिणानीयते। यद्यपि आरब्धे यज्ञे 3 दिनेषु चतसृषु वा दिनेषु उद्गातुः कार्यं न्यूनं, किन्तु पञ्चमे दिने प्रधाने दिवसे सर्वदा तस्यैव कार्यम्। पर्यायेण होतृगणगतानां शस्त्राणि भवन्ति इति चेदपि सर्वेषु शस्त्रेषु गानं तावत् उद्गात एव करोति। तदर्थम् उपगातारः इत्यनेन केचन नियम्यन्ते उद्गात्रा सह गानं कर्तुम्। एवं विचारे अध्वर्युः आहुत्यादिकं सम्पादयति, सर्वं करोति इति अध्वर्यवे। अहौषीत् आहुतिं मन्त्रोच्चारणेन पूरयति होता इति होत्रे दक्षिणानीयते। उदगासीन्म इत्युद्गात्रे दक्षिणादीयते। किं स्विदेव चकृष इति ब्रह्मणे दक्षिणानीयते इति उक्तम्। ब्रह्मा सर्वत्र एवम् अङ्कधारणा इत्युच्यते। दक्षिणोत्तर सव्योरोः उपरि दक्षिणपादः स्थापनीयः। इयम् अङ्कधारणा इत्युच्यते। अङ्कधारणया उपविशति केवलं, न वदति, न गायति, न कार्यं करोति। तस्मै किमर्थं दक्षिणानीयते इति विषये इत्यत्र छन्दसां रसेन हैष आर्त्विज्यं करोति। ऋग्वेदज्ञानमात्रेण हौत्रं कर्तुं शक्यते। यजुर्वेदज्ञानेन श्रौतविद्यायाः सम्पादनेन च आध्वर्यं कर्तुं शक्यते। सामगः सन् तत्र याज्ञिकप्रयोगे निपुणः सन् औद्गात्रं कर्तुं शक्नोति, किन्तु ब्रह्मत्वं कर्तव्यमिति चेत् सः त्रयमपि जानीयात्। यतोहि यस्य यस्य अपराधः सम्भाव्यते सः अपराधः वारणीयः। अपराधे सम्पन्ने किं कर्तव्यम् इति ज्ञानं तस्य स्यादिति ब्रह्मणः उत्कृष्टं स्थानम् उक्तम्। अतः ब्रह्मणः सकाशे निवेदनम् अनुज्ञां विना न किमपि भवति। प्रणयने, धर्मे, क्वचित् गमने सर्वत्रापि ब्रह्मा प्रधानः भवति। स च ब्रह्मा वेदत्रयोक्त सर्वकर्म अभिज्ञः तदेव उच्यते। वेदज्ञानेन अन्यतमम् आर्त्विज्यं कर्तुं शक्यम्, किन्तु ब्रह्मा तु वेदत्रयोक्त सर्वकर्माभिज्ञः स्यात्। येन तत्र दोषे सम्पन्ने वारणं कर्तव्यम्। तस्मात् योग्यतां दृष्ट्वा तत्तदनुज्ञातुं सति प्रमादे समाधातुं च समर्थः। तादृशः ब्रह्मा अपेक्षते। तच्च सामर्थ्यं छन्दोगाः आमनन्ति। एष एव यज्ञः तस्य मनश्च वाक्च वर्तनी। तयोः अन्यतरां मनसा संस्करोति ब्रह्मा। वाचा होताध्वरिरुद्गातान्यतराम्। यज्ञस्य वर्तनी स्थितिः मार्गः द्वेधा भवति। मनसा एकः मार्गः, वाचा एकः मार्गः इति। अयं ब्रह्मा यः अस्ति, यज्ञे आरब्धे अयं यज्ञः कथं कर्तव्यः, अद्य कानि कर्तव्यानि, स च कथं स्यात्, द्रव्यादिकं दुष्टं वा अदुष्टम्, आदौ किं कार्यम्, अस्यां क्रियायां समाप्तायां तदग्रिमं किं कार्यम् इति मनसा विचिन्त्य यज्ञस्य स्वरूपं पश्यति। अन्ये सर्वे वाचा कुर्वन्ति। कृत्स्नः यज्ञः प्रमादराहित्याय मनसा सम्यग् अनुसन्धेयः।
वाचा च वेदत्रयोक्तमन्त्राः पठनीयाः। तत्र मनसा सम्यक् अनुसन्धानं तु ब्रह्मा करोति। तत्र होत्रादयस्त्रयो मिलित्वा वाग्रूपं यज्ञमार्गं संस्कुर्वन्ति। ब्रह्मा तु एक एव मनोरूपं यज्ञमार्गं कृत्स्नमपि संस्करोति, तस्मादस्य अस्ति सामर्थ्यम्। अतः तृतीयपादेन ब्रह्मणः स्तुतिरुच्यते। चतुर्थः पादः तत्र अस्ति यज्ञस्य मात्रां विमीमीत उत्वः। यज्ञस्य मात्राम् अन्यः मिमीते, अन्यः एकः मिमीते। यज्ञस्य मात्रां मिमीते एकः अध्वर्युः। अध्वर्युशब्दस्य कोऽर्थः इत्येतत् अध्वरै युनक्ति, अध्वरै युनक्ति इति अध्वरयुः इति वक्तव्ये अकारस्य लोपेन अध्वर्युः इति। अध्वरै युनक्त्यध्वरस्य नेता इति अध्वर्युः। अध्वरम् अध्वरै युनक्ति, अध्वरस्य नेता। अध्वरी नामकः एकः ऋत्विक् यज्ञस्य मात्रां स्वरूपं विमिमीते, विशेषेण निष्पादयति। तथा च यज्ञानुष्ठानार्थत्वात् अर्थज्ञानस्य यज्ञानुष्ठानार्थत्वात् यज्ञानुष्ठाने तावत् आध्वरस्य प्राधान्यात् इत्युक्तम्। कथम् आध्वरस्य प्राधान्यम् इति वक्तुम् इयं ऋक् प्रमाणत्वेन उपन्यस्ता। एकः होता शस्त्रसम्पादनं करोति, शस्त्रकृत्यं निश्चिनोति। अपरः उद्गाता शक्वरीषु स्तुवते। स्तौति। ब्रह्मा तावत् किं कर्तव्यं किं न कर्तव्यं, कथमयं यज्ञः कर्तव्यः इति मनसैव सर्वं करोति। इत्यतः सर्वे प्रधानाः तावतापि यज्ञस्वरूपनिर्माणमित्येतत् अध्वर्युं विना न भवति। यथा दोषराहित्याय कथमयं यज्ञः कर्तव्यः इति मनसा ब्रह्मा चिन्तयति चेदपि तदुपकारकं कार्यं तु अध्वर्युणैव भवति। यतः वयं चिन्तयामः छात्राः बालाः यदि पठने क्लेशम् अनुभवन्ति चेत् गुरवः बोधयन्ति, भवता कथं पठ्यते, कथं चिन्तनं क्रियते। ते वदन्ति मया त्रिवारं चिन्तितं सिद्धिर्न जाता, एवं चिन्त्यते। आचार्याः आगत्य एवं बोधयेयुः, एवं कुरु, इतोपि द्विवारं चिन्तयतु, कस्य निकटे अनुवादं करोतु इत्येतत् सर्वं तेषां मनसि स्यात्। ते बोधयन्ति। बोधनमात्रेण कार्यसिद्धिर्भवति वा? ते बोधयन्ति। ईदृशं बोधनम् अन्यैः कर्तुं न शक्यते, आचार्यैरेव कर्तुं शक्यते तादृशैरेव। तावतापि तादृशं बोधं ज्ञात्वा मनसि निधाय तैः या सूचना दत्ता तद्रूपेण पठनं शिष्यः करोति चेदेव अर्थसिद्धिर्भवति, ज्ञानं भवति। तद्वदेव यज्ञाङ्गतया शस्त्रनिश्चयं स करोति, होता सम्यक् अस्ति। गायति तु उद्गाता सम्यक्। ब्रह्मापि प्रमादराहित्याय चिन्तनं करोति इति चेदपि अन्ततः यज्ञः केन क्रियते चेत् अध्वर्युनैव। अतः यज्ञस्य स्वरूपनिर्माणम् इत्येतत् निर्माणं तावत् अध्वर्युनैव भवति, तत्र उपकारकाः अन्ये भवन्ति। अतः यज्ञस्वरूपनिर्मापकत्वात् तस्यैव प्राधान्यम्। अध्वर्युनामकः एकः ऋत्विक् यज्ञस्य मात्रां स्वरूपं विमिमीते, विशेषेण निष्पादयति।
मीयतेः निर्मीयते मीयते निर्मीयते इति मात्रा स्वरूपम् इत्यर्थः यज्ञस्य मात्रा तन्निष्पादकत्वं स्वरूपनिष्पादकत्वं च अध्वर्योर्नाम अध्वर्योः नामनिर्वचनात् अवगम्यते अध्वरं युनक्ति इति तद्व्युत्पत्त्यैव तन्निष्पादकत्वम् अध्वर्योः अस्ति अध्वर्युः इत्यत्र छान्दस्य प्रक्रियया लुप्तम् अकारं पुनः प्रक्षिप्य अध्वरयुः इति नाम सम्पादनीयम् अध्वरं युनक्ति अवयवार्थः तादृशः अस्ति अध्वर्युः तेन अध्वर्युणैव अयं यज्ञः सम्पूर्णः भवति स एव अस्य यागस्य स्वरूपं सम्पादयति अध्वरस्य नेता इति तात्पर्यार्थः एतदेव अभिप्रेत्य अध्वर्युवेदस्य यागनिष्पादकत्वद्योतकं निर्वचनं यास्को दर्शयति निरुक्तग्रन्थे मन्त्राः मननात् छन्दांसि छादनात् स्तोमः स्तवनात् यजुर्यजतेः मननान् मन्त्राः कुतः एते मन्त्राः चेत् मननान् मन्त्राः छन्दांसि छादनात् पापकर्मणः एनं छादयन्ति नाम अस्य यथा क्लेशो न स्यात् छन्दांसि आच्छादनं कुर्वन्ति इत्यतः छन्दः इति छादनात् छन्दः इति व्युत्पत्तिः ऐतरेय आरण्यकेऽपि आश्वलायनमहर्षिभिः उक्ता ऐतरेयमहर्षिभिः एवं स्तवनात् स्तोत्रम् स्तोमः स्तवनात् स्तुतिः क्रियते इत्यतः अयं स्तोमः इत्युच्यते यजुः इति किमर्थमुच्यते यजते यजतिः यागः यागः अनेन क्रियते यथा स्तुतिरनेन क्रियते इत्यतः सः स्तोमः छादनमनेन क्रियते इत्यतः तच्छन्दः एवं यागः अनेन क्रियते इत्यतः यजुः अतः यजुर्वेदः इति यः वेदः तेनैव यागः क्रियते तं वेदं विना सम्पूर्णस्वरूपोत्पत्तिर्न भवति इत्यतः स्तोमस्तवनाद्यजुर्यजतेः एवं सति अध्वर्युसम्बन्धिनि यजुर्वेदे निष्पन्नं यज्ञशरीरम् उपजीव्य तदपेक्षितौ स्तोत्रशस्त्ररूपौ अवयवौ इतरेण वेदद्वयेन पूर्यते इति उपजीव्यस्य यजुर्वेदस्य प्रथमतः व्याख्यानं युक्तम् यज्ञाख्यः यः अस्ति सः यजुर्वेदेनैव भवति तदङ्गतया स्तोत्रस्य शस्त्रस्य च विनियोगः इति चेदपि प्रधानस्य सम्पादनं यजुर्वेदेनैव क्रियते अतः उपजीव्यत्वं यजुर्वेदस्य अस्ति उपजीव्यते अनेन इत्युपजीव्यः इति कारणं भवति उपजीवति इत्युपजीवकः इति उपजीवकत्वं ऋग्वेदसामवेदयोः अस्ति उपजीव्यत्वं यजुर्वेदस्य अस्ति इति हेतोः आदौ यजुर्वेदः व्याख्यातः तदेव उक्तम् आध्वर्यवस्य यज्ञेषु प्राधान्यात् व्याकृतः प्राधान्यं नाम किम् इति चेत् यज्ञशरीरसम्पादकत्वं यज्ञस्वरूपसम्पादनमित्येतत् यजुर्वेदेनैव भवति इति हेतोः यजुर्वेदः आदौ व्याख्यातः यजुर्वेदे निष्पन्नं यज्ञशरीरम् उपजीव्य तन्निमित्तीकृत्य तदपेक्षितौ यज्ञशरीरस्य अपेक्षितौ स्तोत्रशस्त्ररूपौ अवयवौ इतरेण वेदद्वयेन पूर्यते स्तोत्ररूप
स्तोत्रस्य सिद्धिः साम्ना शस्त्रस्य सिद्धिः ऋग्वेदेन भवति इति उपजीव्यस्य यजुर्वेदस्य प्रथमतः व्याख्यानं युक्तं तत ऊर्ध्वं साम्नां ऋगाश्रितत्वात्। तर्हि यजुर्वेदः प्रधानः इत्यतः यजुर्वेदो व्याख्यातः इत्येतत्। तदनन्तरं किमर्थं ऋग्वेदे एव व्याख्यायते? कथञ्चित् भवता ऋग्वेदस्य प्राथम्यं तु अत्र नास्ति। यज्ञानुष्ठानार्थत्वात् यज्ञानुष्ठाने तु यजुर्वेदस्य प्राधान्यमेव अस्ति चेत् तर्हि तदनन्तरं किमर्थं ऋग्वेदः व्याख्यायते? अपगते प्राथम्ये अन्तता वा भवतु अन्त्यता वा भवतु, यजुर्वेदानन्तरं किमर्थं व्याख्यायते चेत् प्रधानः यजुर्वेदः व्याख्यातः, तदनन्तरं सामवेदः अस्ति, तथापि साम्नां ऋगाश्रितत्वात् ऋचां व्याख्यानमेव आदौ कर्तव्यम्। साम्नां ऋगाश्रितत्वात् उभयोर्मध्ये प्रथमतः ऋग्व्याख्यानं युक्तम् इति ऋग्वेदः इदानीं व्याख्यायते। अतः प्रतिज्ञायां मङ्गलश्लोके उक्तरीत्या आदौ यजुर्वेदः व्याख्यातः। यजुर्वेदस्य व्याख्यानम् आदौ कथं क्रियते तद्युक्तं वा इति शङ्का आसीत्। ऋग्वेदस्यैव प्राथम्यमस्ति खलु इति सा शङ्का प्रमाणोपन्यासपूर्वकं काचिदृगेवाह इति उतत्व ऋचान्तः कोशामास्ते पुष्पान् गा यत्रन्त्वो गायति शक्वारीषु ब्रह्मात्वो वदति जात विद्यां यज्ञस्य मात्रां विमीमीत उत्वः इति ऋचा यजुर्वेदस्य निष्पादकत्वं वर्णितमिति हेतोः प्रधानभूतशरीरनिष्पादकत्वात् यजुर्वेदस्य प्राधान्यं। तस्माद् आदौ यजुर्वेदः आदौ व्याख्यातः। तदनु तदङ्गभूतत्वात् तदङ्गभूतयोरपि सामवेदस्यापि ऋग्वेदमूलकत्वात् ऋच्यध्यूढं सामगीते इत्यनेन ऋग्वेदमन्त्राणां गानं केवलं तत्र क्रियते इति हेतोः बहवः मन्त्राः ऋग्वेदे पठिताः सेवन्ति। ऋग्वेदे अपठिताः चेत् प्रायेण 75 संख्याकाः ऋचः स्युः। ये मन्त्राः ऋग्वेदे अपठिताः सम्प्रत्युपलभ्यमाने शाकलसंहितायाम् अपठिताः मन्त्राः सामवेदे विद्यमानाः मन्त्राश्चेत् तावन्तः इति केभ्यश्चित् विद्वद्भ्यः अश्रौषम्। तत्र आदौ ऋग्वेदः व्याख्यातः। इदानीं पुनः अन्यैः ये प्रश्नाः पृच्छ्यन्ते तान् प्रश्नान् स्वयमेव उत्थाप्य तत् समाधानं च वक्तुम् आरभते ग्रन्थकारः। तदेव प्राधान्यं तदेव प्राशस्त्यं च सायणभाष्यस्य। यतोहि ऋग्वेदस्य भाष्यं बहवो कारुषुः। स्कन्दस्वामी इत्यन्यतमः, वेङ्कटमाधवः इति केचन आचार्याः। वेङ्कटमाधवीयम् एकं भाष्यम् उपलभ्यते। षड्गुरुशिष्याख्येन विदुषा भाष्यं प्रणीतमित्यपि श्रूयते। अस्य उपलब्धिः नास्ति इति वदन्ति। ब्राह्मणभागस्य भाष्यस्य उपलब्धिरस्ति, संहिताभाष्यस्य उपलब्धिर्नास्ति, किन्तु तेन भाष्यं कृतम् इति। तेषु भाष्येषु सत्स्वपि सायनभाष्यस्यैव प्राधान्यं कथमिति चेत् एवं निस्सन्देहम् अर्थप्रतिपादनवरत्वं सायणभाष्ये भवति। व्याकरणप्रक्रिया अपि बहुत्र विस्तृतया प्रतिपादिता। तत्रापि आदौ आरम्भे यज्ञार्थत्वं वेदस्य इति उक्त्वा अन्यैः वेदस्य मन्त्रभागस्य व्याख्यानम् आरब्धम्। किन्तु सायणाचार्यैस्तावत् उपोद्घातः इति कश्चन भागः आदौ योजितः। तत्र व्याख्येयत्वं प्रामाण्यं
वेदस्य प्रामाण्यं मन्त्रभागानां प्रामाण्यं षडङ्गानाम् उपयोगः इत्यादि विषये विचारः सम्यक् प्रस्तुतः। पौरुषेयत्वम् उत अपौरुषेयत्वम् अपौरुषेयत्वसिद्धिः कथम् इत्यादि विचाराः, ते विचाराः अस्माभिः क्रमेण अस्माभिः द्रष्टव्याः सन्ति। तेषु प्रथमतः ननु वेद एव तावन्नास्ति, कुतस्तदवान्तरविशेषः ऋग्वेदः। बहुधा महतः प्रयत्नेन यजुर्वेदस्य व्याख्यानं कर्तव्यं वा अथवा ऋग्वेदस्य व्याख्यानं कर्तव्यं। ऋग्वेदः एव प्रथमः, तस्यैव प्राथम्यमस्ति इति शङ्का कृता। तदनन्तरं यज्ञे तावत् यजुर्वेदस्यैव प्राधान्यमस्ति इत्यतः यजुर्वेदः एव आदौ व्याख्यायः चेत् ओ ईदृशः कलहः कुतः, वेद एव तावन्नास्ति। शङ्काग्रन्थः अस्ति। अनया शङ्कया वेदो नाम कः इत्यर्थप्रतिपादने तात्पर्यम्। तत्र शङ्काम् आह ननु वेद एव तावन्नास्ति, कुतस्तदवान्तरविशेषः ऋग्वेदः, तथा हि कोऽयं वेदो नाम न हि तत्र लक्षणं प्रमाणं वा अस्ति, न च तदुभयव्यतिरेकेण किञ्चित् वस्तु प्रसिद्ध्यति। लक्षणप्रमाणाभ्यां हि वस्तुसिद्धिः इति न्यायविदां मतम्। भवता वेदः वेदः इति असकृत् उच्यते, सः वेदः एव नास्ति। वेदस्य सत्त्वे तद् अवान्तरविशेषः ऋग्वेदः यजुर्वेदः सामवेदः इत्यादि भेदः, तयोः प्राथम्यं कस्य प्राधान्यं कस्य इति विचारः युक्तः स्यात्। किञ्च वेदस्य सत्त्वे प्रामाण्यशङ्कया किं भविष्यति इति चेत् वेदप्रमाणं चेत् वेदाप्रमाणं चेत् खलु तदनन्तरं तद् भाष्यस्य तस्य व्याख्येत्वं भवति। यदि वेदानामेव प्रामाण्य अभावे व्याख्यानं किमर्थं कर्तव्यम्? अतः वेदानां व्याख्यानार्थम् आदौ वेदः साधनीयः। तत्र शङ्का कोऽयं वेदो नाम न हि तत्र लक्षणं प्रमाणं वा अस्ति, अयं वेदः इत्यत्र किञ्चित् लक्षणं नास्ति, प्रमाणमपि नास्ति। कश्चित् पदार्थः प्रमाणेन सिद्ध्येत्, लक्षणेन सिद्ध्येत्। घटस्य कम्बुग्रीवादिमत्वं लक्षणम् इति लक्षणं लक्षणेन अयं घटः तादृशकम्बुग्रीवादिमान् यः सो घटः इति लक्षणेन घटपदार्थसिद्धिः। किञ्चित् प्रमाणेन सिद्ध्यति, प्रमाणेन सिद्ध्यतः पदार्थस्य अग्रे लक्षणमपि क्रियते, समवायसिद्धिः अनुमीयते, समवायः अनुमानात् सिद्ध्यति इति नैयायिकाः बहुत्र अनुमानेन अनुमित्या सिद्धिं तत्र अनुमितिः प्रमाणम्। तदेव अनुमित्या प्रमाणेन सिद्ध्यतः पदार्थस्य एकत्वे नित्यत्वे च लाघवम्। यदा लक्षणेन कश्चन अर्थः साध्यते तदानीम् एकत्वं नित्यत्वम् अङ्गीक्रियते चेत् लघु भवति इति प्रमाणेन वा सिद्धिः अपेक्षिता, लक्षणेन वा सिद्धिरपेक्षिता। तदुभयमपि नास्ति चेत् तदुभयव्यतिरेकेण लक्षणप्रमाणव्यतिरेकेण न किञ्चित् वस्तु प्रसिद्ध्यति। लक्षणप्रमाणाभ्यां हि वस्तुसिद्धिः इति न्यायविदां मतम्।
अस्तु तर्हि प्रमाणानि कानि? प्रत्यक्षम्, अनुमानम्, उपमानम्, शब्दः इति चत्वारि अस्ति खलु। तत्र किं भवति चेत् प्रत्यक्षानुमान आगमेषु प्रमाणविशेषेषु अन्तिमो वेदः इति तल्लक्षणम्। प्रत्यक्षम्, अनुमानम्, आगमः। आगमो नाम वेदः, शब्दः, शब्दरूपः वेदः। प्रमाणविशेषेषु अन्तिमः वेदः, अतः प्रमाणान्वितमः वेदः, अतः तदेव तल्लक्षणम्। प्रमाणत्वमेव वेदस्य लक्षणम् इति चेत् न मन्वादिस्मृतिषु अतिव्याप्तेः। यथैव वेदस्य प्रामाण्यम् अस्माभिः अङ्गीक्रियते एवं स्मृतीनामपि प्रामाण्यम् अङ्गीक्रियते। यत् प्रमाणं स वेदः इति चेत् स्मृतेरपि प्रामाण्यं प्रमाणता अस्ति, तर्हि स्मृतेरपि वेदत्वापत्तिः। अतः प्रामाण्यं प्रमाणं यत् प्रमाणत्वेन अस्माभिः आश्रीयते सः वेदः इति चेत् प्रमाणत्वेन स्मृतिरपि आश्रीयते इति हेतोः तस्य लक्षणस्य तत्र अतिव्याप्तिः। समयबलेन सम्यक् परोक्षानुभवसाधनम् इत्येतस्य आगमलक्षणस्य तास्वपि सद्भावात्। सम्यक् परोक्षानुभवसाधनम्, परोक्षः अनुभवः, परोक्षानुभवः प्रत्यक्षभिन्नः। परोक्षानुभवसाधनं तावत् प्रमाणम्। इदमेव आगमस्य लक्षणं, वेदस्य लक्षणं स्वीक्रियते। इदं लक्षणं स्मृतिष्वपि अस्ति। ईदृशव्रत आचरणेन इदं फलं लभ्यते इत्यत्र परोक्षानुभवः एव अस्ति। प्रत्यक्षतः इदम् उत्पद्यते इति अस्माभिः द्रष्टुं न शक्यते। तत् साधनत्वं स्मृत्या अवगम्यते इति हेतोः सम्यक् परोक्षानुभव साधनम् इति चेत् तत् स्मृतिषु अतिव्याप्तं भवति। तर्हि एकं पदं योजयामः, अपौरुषेयत्वे सति इति विशेषणं कुर्मः। अपौरुषेयत्वे इति विशेषणदानेन स्मृतीनां प्रमाणत्वेपि पौरुषेयत्वम् अस्ति। अपौरुषेयत्वे सति इति विशेषणात् अदोषः इति चेन्न। वेदस्यापि परमेश्वरनिर्मितत्वेन पौरुषेयत्वात्, स्मृतीनां पौरुषेयत्वात् अपौरुषेयत्वे सति सम्यगनुभवसाधनत्वं वेदस्य लक्षणम् इति स्वीकुर्मः इति चेत् वेदस्यापि पौरुषेयत्वम् अस्त्येव, यतः परमेश्वरनिर्मितत्वात्। तत्र पुनः अपौरुषेयत्वं नाम तत्र पुरुषशब्देन यः कश्चित् पुरुषः इति न, शरीरधारी पुरुषनिर्मितत्वमेव पौरुषेयत्वम् इत्युच्यते। परमेश्वरनिर्मितत्वेपि वेदस्य परमेश्वरस्य शरीरधारित्वं नास्ति। शरीरधारी पुरुषनिर्मितत्व अभावात् अपौरुषेयत्वम् इति लक्षणे पौरुषेयत्वेपि पुरुषस्य निर्वचनम् अन्यथा क्रियते। तादृशः पुरुषः परमेश्वरः न भवति इति हेतोः शरीरधारी पुरुषलक्षणस्य परमेश्वरे अभावात् तेन परमेश्वरेण कृतोऽपि वेदः पौरुषेयत्वं न प्राप्नोति। शरीरधारी पुरुषनिर्मितत्व अभावात् अपौरुषेयत्वं चेन्न। परमेश्वरस्यापि शरीरसद्भावे श्रुतिरेव प्रमाणम्। सहस्रशीर्षा पुरुषः इत्यादि श्रुतिभिः ईश्वरस्यापि शरीरित्वात्। अवयवोत्पत्तिः कथिता अस्ति, एवमस्ति इति ईश्वरस्य शरीरित्वमपि वेदः अङ्गीकरोति, वेदः वदति तत्र पुरुषसूक्तविषये। अतः शरीरधारित्वं परमेश्वरस्य नास्ति इति वक्तुं न शक्यते। उक्तरीत्या शरीरधारित्वमपि आगतम्।
सहस्रशीर्षः पुरुषः इत्यादि श्रुतिभिः ईश्वरस्यापि शरीरित्वात्। हो तत्रापि किञ्चित् वैलक्षण्यं भवति। कथम्? अस्माकं शरीरं भोगसाधनं, सुखदुःखान्वितरसाक्षात्कारो भोगः, तादृशभोगसाधनतया अस्माकं शरीरप्राप्तिः भवति। ईश्वरस्य तु शरीरं भोगसाधनार्थं न भवति। अतः कर्मफलरूपशरीरधारी जीवनिर्मितत्वाभावमात्रेण अपौरुषेयत्वम्। कर्मणः फलं कर्मफलं, कर्मफलरूपं यत् शरीरं कर्मफलरूपशरीरं, शरीरं कर्मफलरूपत्वेन प्राप्तं, तादृशशरीरं धरति इति कर्मफलरूपशरीरधारी। स च असौ जीवः कर्मफलरूपशरीरधारी जीवः। णिप्रत्ययः शरीरधारी। कर्मफलरूपशरीरधारी यः जीवः तादृशजीवनिर्मितत्व अभावेन परमेश्वरेण स्वेच्छया प्राप्तशरीरिणा पुरुषेण कृतस्यापि वेदस्य पौरुषेयत्वं नास्ति। यतः यत्र कर्मफलरूपशरीरधारी जीवः तेन कृतमेव पौरुषेयत्वं तेन कृतत्वमेव पौरुषेयत्वं विवक्ष्यते। अतः कर्मफलरूपशरीरधारी जीवनिर्मितत्व अभावमात्रेण अपौरुषेयत्वम् ईश्वरस्य विवक्षितं तच्च अस्त्येव सम्प्रति वेदस्य इति चेन्न। महता प्रयासेन परमेश्वरस्य कर्मफलरूपशरीरप्राप्तिः नास्ति इति चेदपि तदतिरिक्तानां सर्वेषां शरीरप्राप्तिः कर्मफलादेव इति वक्तव्यम्। अन्येषामपि कर्मफलाभावे अद्वैतता न स्यात्। अतः परमेश्वरातिरिक्तानां सर्वेषामपि जीवत्वम् अङ्गीकर्तव्यम्। यदि जीवत्वम् अङ्गीक्रियते चेत् पुनः क्लेशः। जीवविशेषैः अग्निवायुवादित्यैः वेदानाम् उत्पादितत्वात्। सामान्यतः परमेश्वरेण कृतः वेदः इति चेदपि अग्निवायु आदित्यानां वेदकर्तृत्वेन स्मरणमस्ति। कथं? ऋग्वेद एव अग्नेरजायत यजुर्वेदो वायोः सामवेद आदित्यात् इति ऐतरेय ब्राह्मणे अग्नेः ऋग्वेदः अजायत, वायोर्यजुर्वेदः अजायत, आदित्यात् सामवेदः अजायत इत्यस्ति। तत्र उक्तरीत्या अग्निवायुवादित्यानामपि कर्मफलरूपशरीरधारिजीवित्वम् अस्ति चेत् पौरुषेयत्वं स्यात्। न तेषामपि कर्मफलरूपशरीरधारित्वं नास्ति इति चेत् ऐक्यभङ्गः। परमेश्वरोऽपि तादृशः, एते देवाः अपि तादृशाः इति भविष्यति। न तेषां कर्मफलम् अस्ति, अतः शरीरधारणं भवति इति चेत् पौरुषेयत्वं स्यात् वेदे। श्रुतेः ईश्वरस्य अग्न्यादिप्रेरकत्वेन निर्मातृत्वं द्रष्टव्यम्। तर्हि अग्निरेव ऋग्वेदम् अकार्षीत् चेत् परमेश्वरस्य कः सम्बन्धः चेत् परमेश्वरः प्रयोजकः आसीत्। ब्राह्मणात्मकः शब्दराशिर्वेदः प्रथमं लक्षणं त्यक्त्वा द्वितीयं लक्षणं प्रति आगच्छति। सम्यक् परोक्षानुभव साधनम् इति लक्षणं तत्र विशेषणतया अपौरुषेयत्वनिवेशः कर्तव्यः इत्युक्तम्। मन्वादिस्मृतिषु अतिव्याप्तिवारणाय अपौरुषेयत्वविशेषणं देयम् इत्यारब्धम्। तत्र अपौरुषेयत्वनिर्वचनं दुश्शकम् इति हेतोः अस्तु तर्हि
मन्त्रब्राह्मणात्मकत्वं वेदस्य लक्षणमिति अङ्गीकुर्मः। मन्त्रब्राह्मणात्मकः शब्दराशिर्वेदः इति चेन्न ईदृशो मन्त्रः ईदृशं ब्राह्मणम् इति अनयोः अद्यापि अनिर्णीतत्वात्। नाम संहिताभागे मन्त्रः तेषां संहिताभागे पठितानां पठितानां मन्त्राणां विनियोगः ब्राह्मणभागे आम्नायते इति सामान्यतः उच्यते भेदः। किन्तु बहुत्र वैपरीत्यमपि दृश्यते। संहिताभागे अपठितानामपि मन्त्राणां ब्राह्मणभागे पठनेन विनियोगः दृश्यते। तर्हि ब्राह्मणभागे पठितः यः अस्ति सः मन्त्रो वा न? यदि मन्त्रश्चेत् किमर्थम् अत्र पठ्यते? मन्त्रभागः तत्र किल पठनीयः? यतोहि ब्राह्मणानां मन्त्रत्व अभावादेव मन्त्रब्राह्मणयोः मन्त्रब्राह्मणात्मकत्वम् इत्युक्तम्। यदि ब्राह्मणानां मन्त्रत्वम् अस्ति चेत् पृथक् पाठः न कर्तव्यः। ब्राह्मणपठितानां मन्त्रत्व अभावे तत्र मन्त्राः न पठनीयाः। किन्तु तथा न दृश्यते, साङ्कर्यमपि दृश्यते। ईदृशो मन्त्रः ईदृशं ब्राह्मणम् इति अनयोः अद्यापि अनिर्णीतत्वात्। सर्वासु शाखासु अयं क्लेशः भवति। अयमेव मन्त्रः, संहिताभागात् बहिर्भूताः मन्त्राः न सन्ति इति वक्तुं न शक्यते। मन्त्र ब्राह्मणभागेपि आरण्यकभागेपि कदाचित् मन्त्राः पठ्यन्ते। अतः तयोः निर्णयः दुःशकः। अतः प्रथमं लक्षणं तु न सम्भवति इत्युक्तं विशेषणदानेन विशेषणस्य व्यभिचारात्। द्वितीयलक्षणमपि तत्र अत्यन्तं व्यावर्तकं न भवति। तस्मात् नास्ति किञ्चित् वेदस्य लक्षणम्। नापि तत्सद्भावे प्रमाणं पश्यामः। ऋग्वेदं भगवोऽध्येमि यजुर्वेदं सामवेदम् अथर्वणं चतुस्साहस्रम् इत्यादि वाक्यमस्ति खलु, तत्प्रमाणं भवतु इति चेत् तस्यापि वाक्यस्य वेदान्तःपादित्वेन आत्माश्रयत्वप्रसङ्गात्। यदि वेदानां प्रामाण्यमस्ति चेत् तर्हि वेदान्तर्गतस्य तस्य वाक्यस्य प्रामाण्यं भवेत्। वेदानां प्रामाण्ये सन्दिह्यमाने सति तत्र विद्यमानः मन्त्रः पुनः प्रमाणं कथं भवितुमर्हति इति हेतोः वेदानां लक्षणसद्भाव अभावात् प्रामाण्यं नास्ति। सत्सत्त्वे वेदानां वेदः एव नास्ति। वेदस्य सिद्धिः लक्षणेन अथवा प्रमाणेन वक्तव्या। लक्षणं प्रमाणं नास्ति इति हेतोः वेदो नास्ति इति आशंका। तस्याः शङ्कायाः समाधानम् अग्रे वक्ष्यते। अत्रोच्यते इत्यारभ्य नापि तत्सद्भावे प्रमाणं पश्यामः। ऋग्वेदं भगवोऽध्येमि यजुर्वेदं सामवेदम् अथर्वणं चतुस्साहस्रम् इत्यादि वाक्यं प्रमाणमिति चेन्न तस्यापि वेदान्तःपादित्वेन आत्माश्रयत्वप्रसङ्गात्। यतः कश्चिन् निपुणः सन्नपि स्वस्कन्ध आरोहणं कर्तुं न शक्नोति। न खलु निपुणोऽपि स्वस्कन्धम् आरोढुं प्रभवति। अतः वेदस्य प्रामाण्ये चर्च्यमाने पुनः अन्यद् वेदवाक्यम् उदाहृत्य अस्मात् वेदप्रमाणमिति वक्तुं न शक्नोति। तदपि अत्रैव आगच्छति खलु, पक्षप्रविष्टं भवति। वेद एव द्विजादीनां निःश्रेयसकरः परः इत्यादि स्मृतिवाक्यं प्रमाणम्। वेदः एव पुनः प्रमाणतया न उपन्यसनीयः। तर्हि स्मृतिरेव उपन्यासः क्रियते इति चेत् स्मृतेरपि प्रामाण्यं न सम्भवति। यतः वेदस्य प्रामाण्ये निर्णीते वेदमूलकत्वात् स्मृतीनां प्रामाण्यं साधनीयम्। वेदस्यैव प्रामाण्ये सन्दिह्यमाने चर्च्यमाने स्मृतेः प्रामाण्यं तु सुतरां नास्ति इत्यागच्छति। तस्यापि उक्तश्रुतिमूलकत्वेन श्रुतिमूलत्वेन निराकृतत्वात्। स्मृतेः अपि स्मृतिवाक्यस्यापि उक्तश्रुतिमूलकत्वेन निराकृतत्वात्। अस्तु, प्रत्यक्षादिकमस्तु वेदस्य कथं प्रत्यक्षः
अस्माभिः प्रत्यक्षात् अस्मत्प्रत्यक्षात् प्रमाणम् इति चेत् तर्हि प्राक् अप्रमाणमिति स्यात्। किञ्च प्रत्यक्षं कथं भवितुमर्हति? प्रत्यक्षादिकं तु शङ्कितुमप्ययोग्यम्। अतः प्रमाणेन सिद्धिर्न भवति, लक्षणमपि अव्यभिचरितं न दृश्यते। भो लोके प्रतीतिरस्ति खलु, वेदे उक्तमस्ति भवान् वदति चेत् मम तव वचः वेदवाक्तुल्यः इत्यादिकं वेदविषये व्यवहारः अस्ति खलु इति चेत् प्रसिद्धिरस्ति इति हेतोः सर्वं वास्तवमेव भवति इति नास्ति। वेदविषया तु लोकप्रसिद्धिः सार्वजनीना अपि नीलन्नभः इत्यादिवत् भ्रान्ता। नीलन्नभः इति आकाशे नीलत्वप्रतीतिः सर्वैरपि उच्यते। मेघाद्यभावे विमले प्रभाते रम्यं रमणीयं नीलं नभः अस्ति। तत्र नीलत्वम् अस्ति वा? नास्ति एव, किन्तु सर्वैरुच्यते एव। सार्वजनीना प्रतीतिः, सार्वजनीना इत्यतः तत् प्रामाण्यं न प्राप्नोति, भ्रमः एव। इतिवत् वेदविषया प्रतीतिः सार्वजनीनापि ब्रह्ममूलयुक्ता इति वक्तव्यम्। तस्मात् लक्षणप्रमाणरहितस्य वेदस्य सद्भावः नाङ्गीकर्तुं शक्यते इति पूर्वः पक्षः। इति पूर्वपक्षे प्राक्ते समाधानम् अत्रोच्यते। मन्त्रब्राह्मणात्मकत्वं तावदुष्टं लक्षणम् इत्यादिना। ह्यस्तनीया शङ्का, तस्याः शङ्कायाः उदाहरणं समाधानम् अद्य दृष्टम्। अद्य या शङ्का तस्याः शङ्कायाः समाधिः श्वो द्रष्टा स्मः इत्युक्त्वा अद्यतनीयं चिन्तनम् अत्र उपसंहरामि। यस्य निःश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।